नमस्तुंग शिरश्चुंबि चंद्रचामर चारवे त्रैलोक्य नगरारंभ मूलस्तंभाय शंभवे। सर्वादौ सुरभारत्याः समुपवासकान् आचार्यान् मदनमोहन झावर्यान् परोक्षं नमस्कृत्य श्री रणवीर परिसरे ये आचार्याः उपाचार्याः सहायकाचार्याः अन्ये ये अतिथि प्राध्यापकाः सन्ति छात्राः सन्ति तान् सर्वान् आपृच्छ्य ये च परोक्षरूपेण अस्यां कार्यशालायां संलग्नाः सन्ति तान् सर्वान् आचार्यान् ज्येष्ठान् गुरुकल्पान् नमस्कृत्य आचार्यैः प्रदत्ते विषये यथामति यथा प्रमाणं विवरितुम् उत्सहे। संस्कृतशास्त्राणाम् अध्यापने आभासीय साधनानाम् उपयोगः इति विषयः मह्यम् आचार्यैः प्रदत्तः। आचार्याणाम् उदारता एव यत् मादृशः अपि एतादृशं महान्तं विषयं विवरितुं प्रभवति इति तेषां विश्वासः अथवा तेषाम् उदारता। ते तु सहृदयाः। यद्यपि सहृदय इति शब्दस्य अर्थः बहुधा क्रियते साहित्ये, यतः सर्वेषां हृदयं भवति इत्यतः हृदयेन सहिताः सर्वेपि भवन्ति इत्यतः सर्वे सहृदयाः एव। अस्तु, श्रूयते खलु? आम श्रूयते, सम्यक् श्रूयते। अस्तु, शास्त्राणि आदौ शीर्षकं यद्वर्तते संस्कृतशास्त्राणाम् अध्यापने आभासीय साधनानाम् उपयोगः इत्यत्र वयं पारम्परिकदृष्ट्या यदा चिन्तयामः दलकृत्य विवेचनम् इति अस्माकं परम्परा भवति। संस्कृतशास्त्राणाम् इति तत्र सीमाङ्कितं भवति शीर्षकं। शास्त्रं नाम यद् हितशासकं भवति तत् शास्त्रं। शासनात् शंसनात् चैव शास्त्रं शास्त्रम् इत्युच्यते इति उच्यते किल। एवमेव कुमारिलभट्टैः प्रवृत्तिर्वा निवृत्तिर्वा एवं शास्त्रस्य बहूनि निर्वचनानि बह्व्यः परिभाषाः वर्तन्ते। सरलतया शास्त्रं नाम हितशासकं भवति। हितशासकं यद् भवति तत् सर्वमपि इदानीं मह्यम् अन्नं रोचते, आचार्याः रोटिकाम् इच्छन्ति, तर्हि तदपि एकं शास्त्रमेव, पाकशास्त्रम् इति उच्यते। अस्तु, केवलं न्यायशास्त्रं व्याकरणशास्त्रं वेदान्तशास्त्रम् इति न, अस्माकं भारतस्य इदं वैशिष्ट्यं भवति। अत्र सर्वोऽपि विचारः शास्त्रपदवीम् अधिरोहति। भारतस्य इदं वैशिष्ट्यं भवति। अतः शास्त्रम् इत्युक्ते रसायनशास्त्रं, जीवविज्ञानशास्त्रं, भौतशास्त्रं, मनोविज्ञानशास्त्रम् एवमपि तान्यपि शास्त्राण्येव। एवमेव न्यायशास्त्रं व्याकरणशास्त्रं मीमांसाशास्त्रं तान्यपि शास्त्राण्येव। हितशासकानि यावन्ति सन्ति तानि सर्वाण्यपि शास्त्रपदवीम् अधिरोहन्ति। इतोपि वैशिष्ट्यं नाम अत्र संस्कृतम् इति अस्ति। तर्हि संस्कृतभाषा तत्तादृशी भाषा अथवा संस्कृतं वाङ्मयं तत्तादृशं वर्तते। यदि हास्ति तदन्यत्र यन्ने हास्ति न तत् क्वचित् इत्युक्तदिशा। अत्र सर्वमपि अस्ति। अत्र रसायनशास्त्रमस्ति, पाकशास्त्रमस्ति, जीवविज्ञानशास्त्रमस्ति, किं नास्ति। अतः आधुनिककाले यानि प्रसिद्धानि शास्त्राणि सन्ति तान्यपि अत्र वर्तन्ते। कदाचित् कश्चित् पृच्छेत् गूगल लिंक अस्ति वा इति, तदपि अस्ति। तत् प्रायः आधुनिकैः अस्माकं सूत्रैः चोरितं स्यात्। लिंक परम्परा इति उच्यते किल। महोदय लिंक प्रेषयति। महोदय सम्यक् न दृश्यते महोदय। इदानीं दृश्यते खलु? कट् कट् सम्पूर्णं न दृश्यते महोदय, अर्धमेव दृश्यते। न पश्यतु। इदानीं दृश्यते खलु? दृश्यते महोदय, दृश्यते महोदय, परन्तु सम्पूर्णं न दृश्यते। स्लैड् न दृश्यते सम्पूर्णं। तदेव अहं तु मोबैल् मध्ये कुर्वन् अस्मि किल, अतः एवं भवति। अस्तु महोदय, अस्तु महोदय। मया तु अस्माकं मित्र मणयः ये सन्ति मदन कुमार झावर्याः, तेभ्यः मया PDF दत्तमस्ति। कदाचित् समूहे निक्षिपन्ति, भवन्तः सुखेन तत् सम्प्राप्य
द्रष्टुं शक्नुवन्ति। इदानीं श्रुतं हरति पापानि इति वचनानुसारं केवलं शृण्वन्तु। पीपीटी तु अनन्तरं भवन्तः स्वतः अपि प्राप्तुं शक्नुवन्ति। मम पीपीटी प्रायः अहम् अग्रे गूगल लिंक अपि प्रेषयामि। मया यावन्ति तत्र पीपीटी निर्मितानि सन्ति तानि सर्वाणि भवन्तः करतलामलकवत् प्रयोक्तुं प्रभवन्ति। भवन्तः जम्मू परिसरीयाः वा भवन्तु, भोपाल परिसरीयाः वा भवन्तु, दाताराम पाठक प्रभृतयः अपि अत्र संलग्नाः सन्ति। अहम् आवलीं दृष्टवान्। एवमेव अस्माकं विद्याधर प्रबलवर्याः, कुलदीप शर्मा वर्याः इत्युक्ते राजस्थानीयाः अन्येपि सन्ति। कुलदीप नाम्नि बहवः सन्ति अत्र, अहं दृष्टवान्। अस्माकं सर्वेपि अत्यन्तम् आप्ताः ज्येष्ठाः मार्गदर्शकाः भवन्ति। ते सर्वे अत्र संलग्नाः सन्ति, तेपि जानन्ति। अतः भवन्तः अनन्तरमपि प्राप्तुं शक्नुवन्ति। इदानीं प्रश्नः भवति, संस्कृतशास्त्राणाम् अध्यापने साधनानि, उपकरणानि, विधयः पूर्वम् आसन् वा न वा इति। आसन्नेव। पूर्वमपि संस्कृतशास्त्राणां शिक्षणम् आसीत्, अधुनापि अस्ति, अग्रेपि भविष्यति। परन्तु किमर्थम् आभासीय साधनानां, वर्चुवल् मटीरियल्स् इति यदुच्यते आङ्ग्लभाषायां, तेषाम् आवश्यकता किमर्थम् अनुभूता इत्युक्ते, वस्तुतः मया ब्लाग् मध्ये लिखितमेव इतः पूर्वं। ब्लाग् मध्येपि अहं मध्ये मध्ये लिखन् भवामि। इदानीं मम छात्रास्तु इतोपि अग्रे गत्वा ब्लाग् इति लिखन्तः सन्ति, नाम ब्लाग् इति निर्माणं कुर्वन्तः सन्ति। ब्लाग् तु केवलं लेखनपट्टिका एव भवति, नोट्बुक् एव भवति। ब्लाग् मध्ये भवन्तः वीडियो अपि द्रष्टुं शक्नुवन्ति। एवं सौकर्याणि बहूनि सन्ति। अस्तु, आभासीय साधनानि इत्युक्ते अन्तर्जालाश्रितानि साधनानि। संस्कृतशास्त्राणाम् अध्यापने अन्तर्जालाश्रितानां साधनानाम् अनुप्रयोगः कथं भवेत् इति मम विषयः, मदर्थं प्रदत्तः विषयः। तद्विषये अहं विवरितुम् इच्छामि। इदानीं संस्कृतशास्त्राणाम् अध्यापनविधयः, साधनानि प्रायः वयं जानीमः। ये किञ्चित् वेदादिकं पठितवन्तः, ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः इति पुरुषसूक्तौ, वाण्यैका समलङ्करोति पुरुषं या संस्कृता धार्यते इति अस्माकं मुखमेव साधनमासीत्। पुनश्च प्राचीनकाले यावन्ति शास्त्राणि सन्ति तेषां सर्वेषामपि शास्त्राणां पाठनार्थं प्रयुक्तानि साधनानि इत्युक्ते मुखान्येव अथवा मौखिकाः विधयः एव, ओरल् मेथड्स् एव आसन्। सूत्रविधिः, भाष्यविधिः, टीकाविधिः, व्याख्याविधिः, यावन्तः वा भवन्तः स्वीकुर्वन्तु, प्रश्नोत्तरविधिः, संवादविधिः, एवं साधनानि इत्युक्ते अस्माकं मेथड्स् एव आसन्, मुखमेव प्रधानं साधनमासीत्। तर्हि प्राचीनकाले शास्त्राणाम् अध्यापने सूत्रभाष्यवार्तिकटीकाविधयः सर्वेषां शास्त्राणां, यदि सूत्रं नास्ति, भाष्यं नास्ति, वार्तिकं नास्ति, तत् शास्त्रमेव न भवति इति अस्माकं पूर्वजानाम्, इदानीमपि केचन ये अत्यन्तं वरिष्ठाः शास्त्रपण्डिताः भवन्ति तेषाम् आग्रहः। यदि यस्य शास्त्रस्य सूत्रं नास्ति, सूत्राणि न सन्ति, यस्य शास्त्रस्य वार्तिकं नास्ति, यस्य शास्त्रस्य भाष्यं नास्ति, तत् कथं शास्त्रं भवति? भवतां शिक्षाशास्त्रं कथं शास्त्रं भवति भोः इति तेषां तादृशानां कृतेपि अस्माभिः सुष्ठु उत्तरं दातुं शक्यते। किञ्चित् विचिन्त्य उत्तरं देयं भवति। अस्तु, प्रत्यक्ष अनुमान उपमान शब्दापत्ति शब्द अर्थापत्ति अनुपलब्धिरिति षट् प्रमाणानि यानि सन्ति, वस्तुतः एतानि प्रमाणानि अपि सन्ति, एते विधयः अपि सन्ति। एवमेव दृष्टान्तविधिः, प्रयोगविधिः, एवं बहवः विधयः सन्ति। ये च पौराणिकाः विधयः सन्ति, संस्कृतशास्त्राणाम् अध्यापने एतावत्पर्यन्तम् एतेषामेव उपयोगः आसीत्। पौराणिकाः विधयः इत्यतः आधुनिकाः कथयन्ति एते सर्वेपि अमनोवैज्ञानिकाः, एते सैकोलॉजिकल मेथड्स न सन्ति इति तेषाम् आक्षेपः। आंशिकं सत्यं वर्तते अत्र, परन्तु अत्र इदं द्रष्टव्यं, कोरोना काले विषमपरिस्थितौ श्रूयते खलु? हरि ओम्। श्रूयते कोरोना काले विशिष्य अस्माकं शास्त्रपण्डिताः वस्तुतः किं कर्तव्यविमूढाः अभवन्। यतः सर्वत्र देशे मया पूर्वमेव ये विधयः उक्ताः सन्ति, संवादविधिः, टीकाविधिः, व्याख्याविधिः, प्रश्नोत्तरविधिः, एते सर्वेपि मौखिकाः विधयः इत्यतः भौतिक उपस्थितावेव गुरुशिष्याणां
भौतिक उपस्थितावेव संस्कृतशास्त्राणाम् अध्ययनम् अध्यापनं प्रचलति स्म। परन्तु कोरोना काले विषमपरिस्थितौ गुरुः एकत्र शिष्यः एकत्र इति स्थितिः आसीत्। तदानीम् अनन्यगतिकाः संवृत्ताः अस्माकं शास्त्रपण्डिताः, परन्तु वर्षाभ्यन्तरे एडवर्ड ली थॉर्नडाइक महोदयेन उक्तां प्रणालीम् आश्रित्य प्रयत्नपराजय प्रणाली इति ट्रायल एंड एरर प्रिंसिपल इत्यपि उच्यते। ये शिक्षाशास्त्रेण अत्र संलग्नाः सन्ति ते जानन्ति, थॉर्नडाइक महोदयं जानन्ति। तर्हि प्रयत्नपराजय प्रणालीम् उपयुज्य गूगल मीट, जूम, टीच मीट इत्यादीनां प्रयोगः कथं कर्तव्यः इति वर्षाभ्यन्तरे अधीत्य प्रयत्नपराजय प्रणाल्याः अथवा उपागमस्य आधारेण ते सर्वम् अधीत्य वर्षाभ्यन्तरे ते सुखेन आभासीय साधनानां प्रयोगं कर्तुं प्रशिक्षिताः अभवन्ति। कदाचित् उच्यते किल न कूपखननं युक्तं प्रदीप्ते वह्निना गृहेति। मध्ये कदाचित् समस्या आसीत्। ये अस्माकं मार्गदर्शकाः सन्ति, आचार्याः, ते आबहोः कालात् आरभ्य सामाजिकमाध्यमेषु संलग्नाः सन्ति, परन्तु अन्ये बहवः शास्त्रपण्डिताः एतादृशेषु सामाजिकमाध्यमेषु आसक्तिं नैव प्रादर्शयन्। तेषाम् अभिरुचिरपि नासीत्, परन्तु तेपि यस्य क्वापि गतिर्नास्ति तस्य वाराणसी गतिः इति उच्यते किल। अन्ततो गत्वा तेपि आभासीय साधनानां अनुप्रयोगे कटिबद्धाः अभवन्। मजबूरी इति उच्यते किल, अनन्यगतिकाः संवृत्ताः। अतः इदं संस्कृतशास्त्रशिक्षणस्य इदानीन्तनी स्थितिः, साम्प्रतिकी स्थितिः। इदानीं वयं विषमपरिस्थितौ नैव वर्तामहे, समस्थितिं प्रत्यागच्छन्तः स्मः, परन्तु बहुत्र अद्यापि परोक्षशिक्षणमेव चलति। प्रत्यक्षशिक्षणं नाम ऑफलाइन भवति, परोक्षशिक्षणं नाम ऑनलाइन शिक्षणं भवति। परोक्षशिक्षणमेव तत्र वर्चुअल टीचिंग इति उच्यते। परोक्षसामग्र्यः एव तत्र वर्चुअल मटीरियल्स इति उच्यन्ते। वैशिष्ट्यं नाम एतेषाम् आभासीय साधनानाम् अथवा एतासाम् आभासीय सामग्रीणां प्रयोगः उभयथा शक्यः। प्रत्यक्षरूपेणापि शक्यते, परोक्षरूपेणापि शक्यते। तन्नाम शिष्याणां भौतिक उपस्थितावपि शक्यते, शिक्षाणां भौतिक उपस्थितेः अभावे अपि शक्यते। तन्नाम गृहे उपविश्य, छात्रावासे उपविश्यापि ते पठितुं शक्नुवन्ति। एकः दोषः शास्त्रशिक्षणे किम् इत्युक्ते, अस्माकं ये शास्त्रपण्डिताः आसन्, अस्माकं ये शास्त्रपण्डिताः यथा पाठयन्ति स्म, तेषां सर्वेषामपि पाठानां वा तेषां सर्वेषां विशिष्टानां कौशलानां वा अध्यापन रीतयः भवन्ति किल, स्टैल्स् इति उच्यते। तेषां तासां संग्रहणं रेकॉर्डिंग वयं न कृतवन्तः। बहवः शास्त्रपण्डिताः इदानीं न सन्ति, लक्षशः दिवङ्गताः, कालकवलिताः अभवन्। तेषां पाठम् इदानीं वयं श्रोतुम् अभिलषामः चेत् अस्माकं समीपे किमपि व्यवस्थितं साधनं नास्ति। परन्तु इदानीं तादृशी स्थितिः नास्ति। इदानीं वयं रेकॉर्ड कुर्मः, प्रत्येकमपि विचारं वयं रेकॉर्ड कृत्वा स्थापयामः इत्यतः वयं ज्ञानस्य अथवा शास्त्रस्य संरक्षणं कर्तुं शक्नुमः। प्रिजर्वेशन ऑफ नॉलेज इति उच्यते। एवमेव ज्ञानस्य प्रसारं कर्तुं शक्नुमः। यत्र क्वापि यदा कदापि तत्र समयस्य, देशस्य, कालस्य निर्बन्धो न भवति। इदं वैशिष्ट्यं भवति आभासीय संसाधनानां प्रयोगे। किमर्थम् आभासीय साधनानाम् अनुप्रयोगः कर्तव्यः संस्कृतशास्त्राणाम् अध्यापनावसरे इति कश्चित् पृच्छति चेत् इदमेव उत्तरम्। उत्तरत्रयम् अथवा उदाहरणत्रयं। प्रिजर्वेशन ऑफ ट्रेडिशनल शास्त्रास्, प्राचीनशास्त्राणां परिरक्षणं, प्राचीनशास्त्राणां प्रसारः, प्राचीनशास्त्राणाम् आभासीय साधनानाम् अनुप्रयोगपुरस्सरं विकासः। इदं त्रितयं भवति, त्रयाणां समुदायः भवति। एतेषां प्राप्तिः अथवा एतेषां त्रयाणां तत्त्वानां प्राप्तिः अन्यैः साधनैः नैव शक्यन्ते। अतः संस्कृतशास्त्राणाम् अध्यापने आभासीय साधनानाम् अनुप्रयोगः अवश्यं कर्तव्यः। उच्यते किल सहस्रवर्त्मा सामवेदः इति। सामवेदस्य केवलं सामवेदः प्रायः सर्वे जानन्ति, चतुर्षु वेदेषु अत्यन्तं विशिष्टः भवति सामवेदः। सामवेदस्य 1000 शाखाः आसन्। इदानीं केवलं भारते 3 शाखाः लभ्यन्ते। तदपि अत्यल्पमात्रेण, अङ्गुलिगणनीयाः एव सामवेदिनः
वर्तन्ते। वेदानां सामवेदोऽस्मि इति गीतावचनमपि प्रसिद्धं, परन्तु सामवेदिनः केवलम् अङ्गुलिगणनीयाः एव वर्तन्ते। तदानीम् अस्माकं समीपे प्रिजर्वेशन् आफ् नालेज् अथवा ज्ञानस्य संरक्षणार्थं प्रबलं किमपि आधुनिकं साधनं नासीत्। इदानीं सर्वमपि अस्ति इत्यतः इदानीं वा अस्माभिः आभासीयसाधनानाम् अनुप्रयोगः अवश्यमेव कर्तव्यः। आभासीयसाधनानि श्रूयते खलु महोदय? जी भवान्। अस्तु, अहम् अनुस्यूततया वदन् भवामि, समयः नास्ति, अतः कालेन बद्धाः। तथापि मध्ये यदि विच्छेदः भवति, मम ध्वनिः विलुप्तो भवति, तर्हि भवन्तः अवश्यमेव सूचयन्तु, अहम् अभिज्ञातुं प्रभवामि। आभासीयसाधनानि तत्र अन्तर्जालाश्रितशिक्षणसाधनानि इति, वर्चुवल् इत्यस्य अनुवादः आभासीय इति तत्र कृतः। तस्य औचित्यं द्रष्टव्यं शक्यते, आसमन्तात् भासते इति वक्तुं शक्यते। सर्वं दृश्यते। इदानीं शिष्यस्य भौतिकोपस्थितौ गुरुः यदा पाठयति तदानीं फेस् टु फेस् कम्युनिकेशन् भवति, मुखामुखि शिक्षणं भवति। शास्त्रशिक्षणमपि गुरोः पुरतः शिष्याः उपविशन्ति, वटवृक्षे वा भवतु कक्षायां वा, वटवृक्षस्य अधोभागे वा भवतु कक्षायां वा भवतु, तत्र फेस् टु फेस् कम्युनिकेशन् भवति। अत्र गुरोः मुखं शिष्यः जवनिकायां पश्यति, एवमेव शिष्यस्य मुखं गुरुः अपि जवनिकायां डिस्प्ले मध्ये द्रष्टुं शक्नोति। अतः अत्रापि फेस् टु फेस् भवति, परन्तु डैरेक्ट् न भवति, परोक्षं भवति इत्यतः किञ्चित् अवरं भवति शिक्षणं। शास्त्रशिक्षणस्य किञ्चित् अवरं रूपं भवति, कनिष्ठं रूपं भवति परोक्षशिक्षणं, परन्तु शिक्षणं भवति, लाभाः अनन्ताः सन्ति। तत्र उच्यते किल, एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेष्विवाङ्कः इति। परिदृश्यमानः एकः दोषः दोषत्वेन न गृह्यते, गुणत्वेन गृह्यते। यथा सकलङ्कः चन्द्रः, चन्द्रेपि कलङ्काः वर्तन्ते, परन्तु तत्र दोषत्वेन ग्रहणं न भवति, गुणत्वेन ग्रहणं भवति। एवमेव अन्तर्जालेष्वपि दोषाः स्युः, परन्तु ते दोषाः दोषत्वेन न गृह्यन्ते, गुणत्वेन गृह्यन्ते। वयं मोबैल् उपयोगं कुर्मः, कंप्यूटर् उपयोगं कुर्मः, बहूनि अन्तर्जालाश्रितानि साधनानि इदानीं गूगल् मीट् माध्यमेन, टीच् मीट् माध्यमेन, ज़ूम् माध्यमेन, स्कैपे माध्यमेन, टेलिग्राम् माध्यमेन, एवं वकेरो माध्यमेन, लैव् ब्लैण्डर्स् माध्यमेन, एवं बहूनि साधनानि अथवा बहवः तन्त्रांशाः सन्ति। वस्तुतः एतानि सर्वाणि साधनानि अथवा एते सर्वे तन्त्रांशाः अत्यल्पेषु मूल्येषु ये लभ्यन्ते ते वस्तुतः तादृशाः तन्त्रांशाः विशिष्टैः जनैः अथवा विशिष्टाभिः संस्थाभिः संरचिताः परिरक्षिताः सन्ति। येषां तन्त्रांशानां मूल्यं दशलक्षाधिकं भवति, येषाम् अनुप्रयोगार्थम् अस्माभिः लैसेन्स् अथवा अनुमतिः स्वीकर्तव्या, यस्य तन्त्रांशस्य क्रयणार्थं लक्षशः व्ययीकर्तव्यं भवति, तत्र तु अत्र वयं यानि सौकर्याणि न पश्यामः तानि सौकर्याणि तत्र भवन्ति। उदाहरणार्थं झटिति वयम् इदानीं कोशमत्र द्रष्टुं न शक्नुमः गूगल् मीट् मध्ये, परन्तु तत्र नास्ति, सर्वमपि करतलामलकवत् उपलभ्यते। तर्हि तत्तादृशस्य तन्त्रांशस्य अथवा प्रोग्रामिङ्ग् यः निर्माणं कृतवान् तस्य कृते अस्माभिः धनं दातव्यमेव भवति, अथवा या संस्था भवति तया संस्थया अस्माभिः क्रेतव्यमेव भवति अथवा क्रेतव्यः एव भवति तत्तादृशः तन्त्रांशः साफ्ट्वेर् वा। तर्हि वयम् अल्पमूल्येषु यद् लभ्यते तस्यैव उपयोगं कुर्मः। तत्रापि वयं भारतीयाः, वयं तत् किं कुर्मः, पैरसि ऐटम् एव अधिकं। वयम् अस्माकं एवं न वक्तव्यं, परन्तु सत्यम् एतदस्ति। अस्माकं कंप्यूटर् मध्ये यत् भवति, विण्डोस् वा किमपि भवति किल, विण्डोस् अपि वयं किं कुर्मः, यस्मात् वयं गणकयन्त्रं स्वीकुर्मः सः ओरिजिनल् न स्थापयति। सः किं करोति, यत् पैरसि भवति, तत्र चोरितं भवति, तदेव स्थापयति। ओरिजिनल् साफ्ट्वेर्स् वयं न स्थापयामः, तेन बह्व्यः समस्याः भवन्ति। सर्वे तथा कुर्वन्ति इति न वदामि, येषां परिज्ञानमस्ति ते न कुर्वन्ति, परन्तु अधिकाधिकरूपेण अहं पश्यामि सर्वत्र वाटर्मार्क् विद्यमानमेव भवति। कारणं नाम अस्माकं समीपे मूलः तन्त्रांशः नास्ति। इदानीं बहवः तत्र वीडियो निर्माणं कुर्वन्ति, अहं दृष्टवान्। तत्र किमुच्यते, केन् मास्टर्, अनन्तरं विवो इत्यादि लघु लघु तन्त्रांशान् स्वीकृत्य कुर्वन्ति,
परन्तु अत्यल्पमूल्येषु लभ्यते, 1000 रूप्यकाणि सन्ति। क्रीत्वा यदि प्रयोगं कुर्मः तर्हि उत्तमं भवति, नो चेत् वृथा मध्ये मध्ये एडवर्टैस् भवति, मध्ये मध्ये विच्छेदः भवति, क्लारिटी न भवति, एवं समस्याः सर्व तत्र सन्ति अत्र। परन्तु तन्त्रांशस्य ये निर्माणं कृतवन्तः तेषां दोषः नास्ति, तस्य प्रयोक्तारः ये सन्ति ते प्रयोक्तारः नैतिकाः सन्ति वा, प्रामाणिकरूपेण धनं दत्त्वा क्रीतवन्तः वा इत्यंशाः अत्र प्रधानाः भवन्ति। इदानीम् आभासीयशिक्षणम् आभासीयसाधनानां विषये किञ्चित् संस्कृतेन मया लिखितं, तदेकवारम् अहं पठिष्यामि। अन्तर्जालाश्रितशिक्षणाधिगमप्रक्रियायां गुरुशिष्याः अन्तर्जालकेन्द्रितपाठ्यसामग्रीणां परस्परम् आदानप्रदानमुखेन जीवन्त्याः आभासीयकक्षायाः निर्माणं कुर्वन्ति। इदानीं भौतिकशिक्षणे यदि किञ्चन पुस्तकम् अपेक्षते धावनीयं भवति शिष्येण ग्रन्थालयं प्रति, अथवा भारभूतानि पुस्तकानि सर्वाणि एकस्मिन् कोशे संस्थाप्य भारहरः भवेत् छात्रः, परन्तु अत्र तथा नास्ति। अङ्गुल्याः दर्शनेनैव सर्वमपि आगत्य निपतति, अङ्गुल्यग्रे सर्वाणि पुस्तकानि लभ्यन्ते। एतादृशं सौकर्यं ई लैब्ररीस्, ई बुक्स्, ई कंटेंट अथवा ई लेसन्स्, इलेक्ट्रानिक् मटीरियल्स् इति उच्यते किल, ई लैब्ररी, इलेक्ट्रानिक् लैब्ररी ग्रन्थालयाः, वैद्युतिकग्रन्थालयाः, वैद्युतिकपुस्तकानि, वैद्युतिककोशाः, वैद्युतिकपाठाः किं नास्ति इति वक्तुमेव न शक्यते। एवमेव वीडियोस् अपि बहवः सन्ति। वीडियो विषये विकिपीडिया विषये तु बहु उक्तमेव, अतः तत्र अहं न गच्छामि। अनुदेशकस्थानीयः गुरुः, अत्र इदम् अवश्यं स्मर्तव्यं, यदा गुरुः कक्षायां पाठयति तदानीं सः गुरुः इत्येव उच्यते, यतः छात्रस्य ज्ञानात्मक भावात्मक क्रियात्मक पक्षाणां विकासं कर्तुं गुरुः एव कक्षायां प्रत्यक्षरूपेण उपस्थितः गुरुः एव प्रभवति, न तु अनुदेशकस्थानीयः गुरुः। तर्हि यदा वयम् आभासीय कक्षायाम् आभासीय साधनानां प्रयोगं कुर्वाणाः भवेम, तस्मिन् सन्दर्भे तत्र किमुच्यते, वयं गुरुः टीचर्स् इति न, इन्स्ट्रक्टर् इति पदवीं अधिरोहामः। तर्हि अस्माकम् इन्स्ट्रक्टर् इति उच्यते, अनुदेशकः इति। तर्हि अनुदेशकस्थानीयः कः इत्युक्ते गुरुः, शिक्षकः। समकाले एव आभासीय कक्षायाम् आभासीय साधनानाम् अनुप्रयोगावसरे गुरुः समकाले एव स्थानस्थान् विभिन्न स्थानेषु वा स्थितान् छात्रान् प्रत्यक्षं परोक्षं वा एकत्रीकृत्य अनुदेशनं दातुं शक्नोति। इदं वैशिष्ट्यं सामान्यकक्षायां न भवति। सामान्यकक्षायामपि आभासीय साधनानाम् अनुप्रयोगः शक्यः, तत्र गुरोः प्रत्यक्षोपस्थितिः भवति, परन्तु यादृशं सौकर्यम् आभासीय कक्षायां भवति, गुरोः प्रत्यक्ष उपस्थितौ, शिष्याणां प्रत्यक्ष उपस्थितौ, गुरोः परोक्ष उपस्थितौ, शिष्याणां च परोक्ष उपस्थितौ, गुरोः स्थानमन्यत्, शिष्याणां स्थानमन्यत्, गुरोः स्थानमपि एकमेव, शिष्याणां स्थानमपि तदेव, एवं यथा वा भवतु अत्र। अथवा केचन छात्राः कक्षायाम् उपस्थिताः, केचन छात्राः टेक्नोलॉजी लैब मध्ये उपविष्टाः अनुदेशकेन, तन्नाम गुरुणा सह, केचन छात्राः छात्रावासी स्युः, अन्ये केचन छात्राः गृहे स्युः, अन्ये केचन छात्राः सायंकाले पश्येयुः। सर्वेषां कृते अवसरः अत्र वर्तते। एतादृशं सौकर्यं सामान्यशिक्षणे न भवति इत्यतः आभासीय साधनानाम् अनुप्रयोगः कर्तव्यः इति उच्यते। छात्राः कालान्तरे स्वाभीष्टसमये च पाठ्यसामग्रीं करतलामलकवत् सम्प्राप्तुमपि अत्र अवसरः वर्तते। प्रायः एतादृशः अवसरः, एतादृशं सौकर्यम् अन्येषां विधीनाम् अन्येषां साधनानाम् अनुप्रयोगावसरे न भवति इत्यतः सर्वैरपि आभासीय साधनानि प्रयोक्तव्यान्येव। A virtual classroom is an online teaching and learning environment where teachers and students can present course materials, engage and interact with other members of the virtual class, and work in groups together. The key distinction of a virtual classroom is that it takes place in a live. जीवन्त्याः कक्षायाः निर्माणं वयं स्रष्टुं शक्नुमः। Synchronous setting. Online coursework can involve the viewing of
प्री रेकॉर्डेड एसिंक्रोनस मटीरियल समकालिक सामग्र्यः असमकालिक सामग्र्यः इति समकाले अपि साधनानाम् उपयोगं कर्तुं शक्नुमः क्वचित् साधनानि तस्मिन् सन्दर्भे उपयुक्तानि असमकालिकानि यानि साधनानि भवन्ति तेषामपि प्रयोगः भवितुमर्हति परन्तु वर्चुवल् क्लास् इत्युक्ते तत्र लैव् इंटरैक्शन भवेदेव तयोः मध्ये इंस्ट्रक्टर्स् एंड पार्टिसिपेंट्स् अनुदेशकाः ये भवन्ति ये भागग्राहिणाः भवन्ति तेषां मध्ये जीवन्त्याः अन्तःक्रियायाः सत्त्वे एव आभासीय कक्षा इति उच्यते तदभावे न भवति परन्तु वीडियो कॉन्फरेंस इति यदुच्यते तदपि आभासीय सामग्री आभासीय कक्षा इति वक्तुं न शक्यते वीडियो कॉन्फरेंस किञ्चित् भिन्नं भवति यतः फीडबैक इति यदुच्यते तद् व्यक्तिशः स्वीकर्तुं तावन्ति सौकर्याणि न भवन्ति पुनः प्रश्नकरणावसरे वा छात्राणां नियन्त्रणे वा अत्र यावन्ति सौकर्याणि भवन्ति तान्ति सौकर्याणि तत्र न भवन्ति इदानीं लाइव बाइंडर्स अस्ति प्लेन बोर्ड अस्ति स्काइपे अस्ति जूम रूम्स अस्ति प्रेजी अस्ति क्विजलेट अस्ति वकेरो अस्ति एडियोसिटी ध्वनिः शास्त्रपाठानां ध्वनिसंग्रहं कृत्वा वयं प्रेषयितुं शक्नुमः ऑडियो रेकॉर्डिंग विषये एतादृश तंत्रांशानाम् उपयोगः किमर्थम् इति कश्चित् पृच्छेत् सामान्यतः सर्वेषां समीपे एंड्रॉइड मोबाइल भवति इति कश्चित् वदेत् परन्तु वयम् इदानीम् ओपन बुक एग्जाम यदा आसीत् तदानीं दृष्टवन्तः अस्माकं छात्राणां दयनीयां स्थितिं यत् बृहत् बृहत् तत्र फाइल्स् भवन्ति तेषां रस्वीकरणं छात्राः कथं कर्तव्यम् इति न जानन्ति अतः केनचित् उत्तरपत्रिकाः प्रेषिताः इति सः वदति परन्तु नैव प्राप्ताः कैश्चित् उत्तरपत्रिकाः प्रेषिताः पुटद्वयम् आगतं पुटद्वयं नागतम् एवं समस्याः बह्व्यः भवन्ति एवमेव ध्वनेः अपि संग्रहार्थं विविधाः विशिष्टाः तन्त्रांशाः सन्ति एकघण्टात्मकस्यापि तन्त्रांशस्य अत्यल्प एमबी रूपेण परिवर्तनं कृत्वा ध्वनिपाठानामपि वयं स्थापयितुं शक्नुमः एतत् लाइव मध्येपि प्रयोक्तुं शक्यते रेकॉर्ड कृत्वापि उपयोक्तुमपि शक्यते उभयतः प्रयोगः शक्यते यथा इदानीं वयं गूगल मीट मध्ये कुर्मः एतस्य समकाले यूट्यूब मध्ये प्रयोगः भवति एतस्य रेकॉर्ड भवति इत्यतः कालान्तरे फेसबुक मध्ये वा अन्येषु सामाजिक माध्यमेषु एतेषां प्रसारमपि कर्तुं शक्यते समकालेपि शक्यते विषमकाले अथवा असमकालेपि शक्यते ब्लू लाइट ब्लॉकिंग ग्लासेस अद्यत्वे सन्ति यतः बहुकालं यावत् कंप्यूटर अथवा मोबाइल इत्यादीनां दर्शनेन टैब इत्यादीनां दर्शनेन नेत्रयोः हानिः भवति इति उच्यते महोदय श्रूयते खलु हरि ओम् पंडितजी श्रूयते श्रूयते दृश्यते खलु दृश्यते किञ्चित् जूम् औट् करोति चेत् सम्पूर्णं द्रष्टुं शक्ष्यामः अस्तु इतोपि न शक्यते भो अन्तु सामान्यं साधनम् उपयोगं अस्तु तर्हि ग्रामटिकायाम् एतावन्ति सौकर्याणि लब्धानि इत्येतदेव मम सौभाग्यम् इति भावयामि अस्तु ब्लू लाइट ब्लॉकिंग ग्लासेस यद् वर्तते तेषां प्रयोगः कर्तुं शक्यते एकं तु अस्ति वर्चुवल क्लासरूम करणीयं वर्चुवल मटीरियल्स् क्रेतव्यम् इत्युक्ते तत्र नेहना नास्ति किञ्चन इति नयेन लक्षशः रूप्यकाणि व्ययीकर्तव्यानि भवन्ति परन्तु लाभोऽपि वर्तते परन्तु एतेषां सर्वेषां क्रयणं कथम् इति चिन्तनीयं मिनी व्हाइट बोर्ड अपि भवति मिनी व्हाइट बोर्ड डिस्प्ले अपि लभ्यते एतत् कदाचित् फ्री रूपेणापि लभ्यते समकाले एव छात्रः स्वीयं सन्देहं लिपिबद्धरूपेण मौखिकरूपेणापि प्रकटीकर्तुं शक्नोति छात्रस्य सन्देहः निर्दिष्टस्य छात्रस्य सन्देहः अथवा संशयः अथवा जिज्ञासा निर्दिष्टस्य छात्रस्य सन्देहं जिज्ञासां वा प्रश्नं वा अनुदेशकः नियन्त्रकः एव भवति सः कंट्रोल सिचुएशन मध्ये भवति नेचुरल सिचुएशन मध्ये न भवति वर्चुवल क्लासेस वर्चुवल मटीरियल्स अपि कंट्रोल सिचुएशन मध्ये भवति
सः तस्यैव छात्रस्य प्रतिक्रियां लिपिबद्धां वा भवतु मौखिकप्रतिक्रियां स एव श्रोतुं शक्नोति। अन्यैः श्रोतव्यमिति नास्ति, अन्यान् सर्वान् म्यूट् कृत्वापि स्थापयितुं शक्नोति। पुनश्च तेन यद्लिखितं तत् सः दृष्ट्वा, यतः तस्य व्यक्तिगतः प्रश्नः, व्यक्तिगतः सन्देहः, तं व्यक्तिगतसन्देहं परिष्कर्तुं शक्नोति। सामूहिककक्षायां सामूहिकशिक्षणे पारम्परिकशिक्षणे एतादृशं सौकर्यं नास्ति। अतः आभासीयसाधनानां प्रयोगावसरे बहवः लाभाः। नाइस् कैन्सलिंग हेडफोन्स् अपि अद्यत्वे लभ्यन्ते। उदाहरणार्थम् इदानीम् अहम् एसी स्थापितवान् इति चिन्तयन्तु, ततः ध्वनिः आगच्छति, मध्ये वाहनानि गच्छन्ति, काचित् मध्ये उक्तवती जल्दी आना इति। नीलाभ तिवारी कुलदीप शर्मा महोदयाः यदा व्याख्यानं कुर्वन्तः आसन् तदानीम् एका मध्ये भाषणं कृतवती, म्यूट् एव न कृतवती सा महोदया। एवं मध्ये मध्ये डिस्टर्बेन्स् भवति, तर्हि वयं बाह्य सौण्ड् रेकार्डिङ्ग् रूम् भवति अस्माकम्। इदानीं सौण्ड् प्रूफ् रूम्स् अपि भवन्ति, क्वचित् तादृश हेड्फोन्स् अपि भवन्ति येषां सहयोगेन वयं बाह्यध्वनिं वा अनपेक्षितध्वनिं वा कंट्रोल कर्तुं शक्नुमः। अत एव उच्यते कंट्रोल् सिचुएशन् इति। परिस्थितिः शिक्षणाधिगम प्रक्रिया नियन्त्रिता भवति, सामान्यतः न भवति। तत्र डॉक्युमेंट कैमरा अपेक्षते, लैपटॉप स्टैंड अपेक्षते, वायरलेस कीबोर्ड एंड माउस एतत्तु प्रायः अस्माकं समीपे वर्तन्ते। केवलं तत्तादृशाः विशिष्टाः तन्त्रांशाः न वर्तन्ते येषां क्रयणम् अस्माभिः कर्तव्यं, यदर्थं लक्षशः व्ययीकर्तुमपि अस्माभिः सिद्धैः भाव्यम्। इदानीम् आभासीय सामग्रीणां प्रयोजनानि कानि इति वयम् एकैकशः पश्यामः। प्रथमं भवति व्यक्तिगतम् अनुदेशनं भवति। सामान्यतः वयं चिन्तयामः कक्षायां मनोवैज्ञानिकः सिद्धान्तः अपि एषः एव। यदा वयं शास्त्राध्ययनरताः आस्म गुरुकुलेषु, तदानीम् अध्ययनरतानां छात्राणां पाठशालासु अथवा पारम्परिकगुरुकुलेषु अध्ययनरतानां छात्राणां संख्या प्रायः एकैकस्मिन् शास्त्रे 5, 8, 10 एवम् आसीत्। तर्हि व्यक्तिगत अनुदेशने, व्यक्तिगत शिक्षणे सुमहान् अवसरः अस्माकं सर्वेषां गुरूणां कृते आसीत्। इदानीं तु तत्र कक्षायाम् इत्युक्ते क्वचित् 55 छात्राः, क्वचित् 100 छात्राः अपि भवन्ति। 100 कौरवाः इति उच्यते किल, 100 छात्राः अपि भवन्ति। तर्हि एकैकस्य छात्रस्य समस्या का इति अवगन्तुमेव न शक्यते। वस्तुतः अटेंडेंस अहं न स्वीकरोमि कक्षायाम्, अनन्तरं कदाचित् स्वीकरोमि अथवा कक्षानायकं सूचयिष्यामि। किमर्थम्? इदानीम् अञ्जलि अस्ति अत्र, अञ्जलि इदानीं गूगल मीट मध्ये प्रथमस्थाने अञ्जलि इति अस्ति। 217 मेंबर्स् आसन् यदा दृष्टवान्। सर्वान्ते हेमन्त नायक इति रोल नंबर 74 वा किमपि अस्ति। तर्हि एतेषां सर्वेषां नाम अहं प्रष्टुं यदि उद्युक्तः भविष्यामि तर्हि निर्देशकैः 1 घण्टात्मकः कालांशः विशिष्टव्याख्यानाय न तत्र ये भागग्राहिणः सन्ति तेषां परिचय स्वीकरणे एव गच्छति। व्यक्तिगत अनुदेशनं सामान्य शिक्षणे अथवा सामूहिक शिक्षणे अथवा पारंपरिक शिक्षणे कष्टाय कल्पते, परन्तु अत्र तत्तादृशी समस्या नास्ति। व्यक्तिगत समस्यां व्यक्तिगत रूपेण प्रकटीकर्तुं, पुनः व्यक्तिगत समस्यां व्यक्तिशः परिहर्तुमपि आभासीय साधनानि साहाय्यम् आचरन्ति। सामूहिक शिक्षणे सामूहिक साधनानां अथवा पारंपरिक साधनानां प्रयोगावसरे ब्लैक बोर्ड वा भवतु, टेक्स्ट बुक इत्यादीनि यानि उपकरणानि सन्ति, साधनानि सन्ति, तेषां प्रयोगे एतावन्ति सौकर्याणि न भवन्ति। व्यक्तिगतानुदेशनं तत्र गगनकुसुमायते, मृगमरीचिकायते, परन्तु आभासीय साधनानां प्रयोगावसरे उपयोगावसरे व्यक्तिगतानुदेशनं सुखेन सम्भवति इति अयमेकः लाभः। एकत्रैव वैद्युतिक कोशग्रन्थफलकादीनाम् अवाप्तिः। एकस्मिन्नेव स्थाने यत्र शिष्यः उपविष्टः भवति तत्र जवनिकायामेव एकैकत्र आवल्यां क्रमशः तत्र भवन्ति। तत्र सः किं वाञ्छति तत् स्वीकृत्य पठितुं शक्नोति। यदि सन्देहः अस्ति, इदानीम् अस्माकम् आचार्याः शृण्वन्तः सन्ति वा न वा,
मदन मोहन झा वर्याः निर्देशकाः ते एकवारं तत्र फेस्बुक मध्ये लिखितवन्तः आसन् संस्कृतस्य कार्याणि तत्र मया क्रियन्ते कदाचित् ते चिन्तयन्ति एवम् अहम् अस्मि यतः अहं किमपि न जानामि इति कृत्वा कदाचित् जनाः चिन्तयन्ति मत्तः लाभान्विताः भवन्ति परन्तु अहं तथा न चिन्तयामि मम तु जनाः यद्वा वदन्तु अहं तस्य कार्यं करोमि संस्कृतस्य कार्यम् इत्युक्ते जनाः यद्वा वदन्तु अहं करोमि इति तदानीं तत्र फेस्बुक मध्ये बह्व्यः प्रतिक्रियाः प्रदत्ताः आसन् तत्र बलदेवानन्दसागर वर्याः ये सन्ति आचार्याः सुपरिचिताः तैः एका प्रतिक्रिया दत्ता 30 वर्षेभ्यः प्राक् आकाशवाण्याम् अस्माभिः यदा वार्तानां सज्जीकरणावसरे कियान् परिश्रमः कृतः आसीत् इदानीं वार्ता सज्जीकर्तव्या इत्युक्ते भवद्भिः यः तन्त्रांशः निर्मितः अस्ति सः तन्त्रांशः करतलामलकवत् उपलभ्यते तं तन्त्रांशम् उपयुज्य अहं क्षणाभ्यन्तरे वार्तां निर्मातुं सज्जीकर्तुं प्रभवामि अतः भवतां यद् योगदानं वर्तते तद् अनुपमं वर्तते इति अतः तत्र तेषां या प्रतिक्रिया आसीत् वास्तविकी प्रतिक्रिया भवति ते प्रामाणिकाः भवन्ति मनसि वचसि काये तत्र एकरूपता दृष्टा आचार्याणां बलदेवानन्द सागरवर्याणाम् इतोपि बह्व्यः प्रतिक्रियाः तत्र फेस्बुक मध्ये दृष्टाः आसन् यद्वा भवतु कदाचित् एतादृशी कार्यशाला अन्यत्र न भवति अहं जानामि सर्वत्र कार्यशालाः आयोजयितुं शक्यन्ते अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः इति परन्तु आचार्याणां कृते इदमेव अहं निवेदयितुम् इच्छामि अन्यत्र न कुर्वन्ति इति अपि क्वचित् उत्तममेव दुःखस्यापि विषयः सुखस्यापि विषयः सुखस्य दुःखस्य कथं संयोगः इत्युक्ते सुखं हि दुःखान्यनुभूय शोभते घनान्धकारेषु दीपदर्शनम् तत्र शास्त्रेषु काव्येषु बहवः दृष्टान्ताः दत्ताः सन्ति कार्यशालाः अन्यत्र न आयोज्यन्ते इति दुःखस्य विषयः परन्तु भवन्तः आयोजयन्तः सन्ति इति सुखस्य विषयः सुखं केवलं सुखमेव भवति चेत् तस्य महत्त्वं न भवति दुःखमपि भवेत् मध्ये यथा अन्धकारे दीपस्य दर्शनेन एव दीपस्य महत्त्वं ज्ञायते सामान्यपरिस्थितौ यदि दीपस्य भवति अथवा प्रकाशे अथवा दिवसे यदि दीपं गृहीत्वा आगच्छति तस्य महत्त्वं न भवति अन्धकारे यदि घनान्धकारेषु दीपदर्शनम् इति उक्तम् एवं भवति संस्कृत शिक्षणे तत्रापि आधुनिके काले यावन्तः आभारतं व्याप्ताः संस्कृतज्ञाः वर्तन्ते तेषु प्रथमस्थाने आचार्याः मदन मोहन झा वर्याः सन्ति तत्र सन्देहः एव नास्ति केचन वदन्ति तत्र किमपि कर्तुं न शक्नुवन्ति तादृशाः तेषां विषये तु भाषणमेव न कर्तव्यं कदाचित् एतादृशाः अपि तत्र बुद्धिजीविनः दृष्टाः संस्कृतकार्यम् इत्युक्ते अस्माकं पेटेण्ट् अस्माकं पैतृकम् इति चिन्तयन्ति तत्तादृशाः अपि दृष्टाः तेषाम् इदानीं मास्तु प्रक्षालनाद्धिपङ्कस्य दूरादस्पर्शनं वरम् इत्युक्तत्वात् तेषां विषये इदानीं चर्चा मास्तु परन्तु संस्कृतकार्यं यः कोऽपि कर्तुं शक्नोति तत्र चन्द्रकान्त शुक्लवर्याः अद्य संलग्नाः झटिति आचार्यैः तेषां परिचयः कारितः अहं बहुपूर्वात् तान् जानामि यतः संस्कृतार्थं बहु कार्यं कुर्वन्ति एतादृशाः बहवः सन्ति बहून् वयम् अभिज्ञातुं प्रभवामः कदाचित् ये पट्टभद्रहितासक्तयः भवन्ति बड़े बड़े लोग ते कदाचित् अभिज्ञात्वापि अभिज्ञाय अपि न परिगणयन्ति इत्युक्ते क्वचित् दुःखं भवति परन्तु तेषां तोषणार्थं न सुरभारत्याः तोषणार्थं वयं कार्यरताः इत्यतः तेषां विषये अस्माभिः चिन्तनं न करणीयम् द्वितीयं नाम आभासीय साधनानाम् अनुप्रयोगावसरे परिदृश्यमानः लाभः नाम ग्राह्यमूल्यानां सम्पादनं तत्र सरेण्डर् वेल्यू इति उच्यते उदाहरणार्थम् एकः छात्रः अद्य कक्षाम् आगन्तुं न शक्नोति अथवा अस्मिन्नेव सन्दर्भे तस्य शिरोवेदना आगता ज्वरः अस्ति इदानीं कश्चित् छात्रः ज्वरग्रस्तः चेत् गुरुः स्वयं वदति सप्ताहं न मासपर्यन्तं नागच्छतु तर्हि सः तेन पाठेन वञ्चितः भवति उदाहरणार्थं बहवः छात्राः राजीव गान्धी परिसरस्य वा भवतु जम्मू परिसरस्य वा भवतु मम व्याख्यानं श्रोतुं नैव शक्ताः स्युः ते कुत्र गृहे स्युः अथवा निद्रावस्थायां स्युः तर्हि या निशा सर्वभूतानां यस्यां जागर्ति संयमी सा निशा पश्यतो मुनः इति उच्यते किल अस्माकं निद्रासमयः तेषां जागरणसमयः अस्माकं जागरणसमयः तेषां निद्रासमयः स्यात्
तत्तादृशानां कृतेपि ग्राह्यमूल्यानि आभासीय शिक्षायां वर्तन्ते। इदं वैशिष्ट्यं भवति। ग्राह्यमूल्यानि सम्पादयितुम् आभासीय साधनानि साहाय्यम् आचरन्ति। यावत् तैलं तावत् व्याख्यानम् इत्येषा स्थितिः सामान्य शिक्षणे। उदाहरणार्थं दीपे तैलं भवति, यावत् पर्यन्तं दीपे तैलं भवति तावत् पर्यन्तं व्याख्यानम् इति तत्र उच्यते किल। तत्र उच्यते किल, जब तक सेमिनार है तब तक हम है, यदा सेमिनार समाप्तम् अस्माकं कार्यमपि समाप्तम् इति केचन भावयन्ति। तद्वदेव शिक्षणमपि कथम् इत्युक्ते यावत् तैलं तावत् व्याख्यानम् इति। कदाचित् कश्चित् पृच्छेत्, अत्रापि आभासीय कश्चित् शास्त्र पारंपरिक विधेः परमभक्तः कश्चित् वदेत्, भवतामपि तत्तादृशी स्थितिः, यावत् ऑनलाइन तावत् व्याख्यानम् इति भवेत् इति। परन्तु वैशिष्ट्यं नाम मम ऑनलाइन अथवा इंटरनेट सौकर्यं न भवति चेदपि मया यत् कृतं तद् रेकॉर्डेड रूपेण सर्वदा भवति इत्यतः तस्य यस्य श्रोतुः ऑनलाइन भवति अथवा अन्तर्जाल सौकर्यं भवति चेत् सः श्रोतुं प्रभवति। अतः अत्र सौकर्यं तु अधिकम् अस्ति एव, परन्तु पूर्णरूपेण अन्तर्जालाश्रितं भवति। आभासीये तु कणशः क्षणशश्च शिक्षणं सम्भवति। किमपि त्यक्तमिति वक्तुं न शक्यते, कणशः क्षणशः भवति। मया पूर्वमेव उक्तम्, अटेंडेंस निमित्तमेव 15 मिनिट्स् गच्छति। एकघण्टात्मकः कालांशः चेत् 55 स्टूडेंट्स् भवन्ति चेत् अस्माभिः अटेंडेंस योगक्षेमं विचार्य ततः परम् अटेंडेंस स्वीकृत्य कक्षारम्भार्थं कियान् कालः गच्छति इत्युक्ते 15 मिनिट्स्। अनन्तरं पुनः वार्तां कृत्वा एवं भवति। शिक्षाशास्त्रशिक्षणं तु अत्यन्तं विशिष्टं भवतु। तर्हि एतादृशी समस्या ऑनलाइन मध्ये न भवति, पॉइंट टू पॉइंट भवति। कणशः क्षणशः शिक्षणम् अत्र भवति। क्वचित् शास्त्रशिक्षणे समस्याः भवन्ति। वस्तुतः फेस टू फेस कम्युनिकेशन अद्यत्वे सोशल डिस्टेंस इति यदागतं तदारभ्य अहं चिन्तयामि वर्चुअल क्लासरूम अथवा वर्चुअल मटीरियल्स् इत्यस्य महत्त्वं द्विगुणितं जातम् इति। इदानीं प्रकृतमनुसरामः। आचार्याः भवद्भिः बहु उक्तं, परन्तु भवद्भिः किमपि कृतं वा शास्त्रशिक्षणे अथवा भवद्भिः किमपि मटीरियल् आरोप्यते वा इति कदाचित् कश्चित् पृच्छेत्। यदि न पृच्छते अहमेव परिकल्प्य वदिष्यामि। क्वचित् भवतां कृते प्रश्नोत्तरार्थमपि अवसरं कल्पयिष्यामि, तदानीं वक्तुं प्रभवन्ति। मीमांसा दर्शने शिक्षायाः उद्देश्यानि अहं प्रथमपत्रं पाठयिष्यामि प्रथमवर्षीयाणां कृते, तृतीयपत्रं पाठयिष्यामि द्वितीयवर्षीयाणां कृते। शिष्टानि पत्राणि लभ्यन्ते चेत् पाठयितुमपि शक्नोमि, यतः बहु कष्टं भवति सामान्य शिक्षणे। परन्तु अन्तर्जालाश्रितशिक्षणे अस्माकं कार्यम् आरम्भे कष्टाय कल्पेत, परन्तु अनन्तरं तु अत्यन्तं सुलभं भवति। अहं सेकेंड्स् मध्ये उदाहरणार्थं यदि कश्चित् भाषमाणः अस्ति इति चिन्तयन्तु, अहं तन्मध्ये तस्य भाषणं शृण्वन् एव टैप् कृत्वा तत् सेटिंग कृत्वा डिस्प्ले मध्ये तस्य भाषणात् परमेव विदिन् 5 मिनिट्स् मध्ये अहं तद् अपलोड कर्तुं प्रभवामि, तद् ब्लॉग मध्ये निक्षेप्तुं प्रभवामि। कथम् इत्युक्ते अभ्यासः। यदि एकवारम् अभ्यासः भविष्यति, इदानीं छात्राः अत्र अधिकाः शृण्वन्तः सन्ति, अहं जानामि बहवः साहु पंडा बारिक् प्रभृतयः अत्र शृण्वन्तः सन्ति। ते अवश्यं जानन्तु, अग्रे कालान्तरे भवतां यदा शिक्षणं भवति अथवा भवन्तः यदा शिक्षकपदवीम् अधिरोहन्ति तदानीं पूर्णरूपेण एतद् आन्लैन् एजुकेशन् एव भवेत्। वक्तुं न शक्यते अग्रिमा स्थितिः कीदृशी भवति इति। अतः भवन्तः अवश्यं पुनः भवन्तः बहवः तत्र बैच द्वयम् अस्ति इति अहं चिन्तयामि। 110 प्रायः अत्र ये संलग्नाः जम्मू परिसरीयाः एव अधिकाः छात्राः सन्ति। भवन्तः आचार्याणां मार्गदर्शने यथाशीघ्रम् आभासीय साधनानाम् अनुप्रयोग विज्ञानम् अधिगम्य यदि बहिः गच्छन्ति तर्हि भवन्तः अत्यद्भुतं कार्यं कर्तुं शक्नुवन्ति। भवन्तः यस्यां प्रौढशालायाम् अथवा यस्मिन् विद्यालये भवन्तः भवन्ति तत्रापि भवतां महत्त्वं भवति। तदभावे संस्कृत अध्यापकः इत्युक्ते अत्यन्तं कष्टं भवति, सः किमपि न जानाति, पारम्परिकः इति आक्षेपाः अस्माकम् उपरि आगच्छन्ति, अहं जानामि। अतः वयं किञ्चित् अपडेटेड भवेम। वयं संस्कृत अध्यापकाः हम किसी से कम नहीं इति प्रदर्शयितुं यावत् सामर्थ्यम् अपेक्षते तत् सामर्थ्यम् अस्माभिः सर्वैरपि छात्राध्यापकैः सम्पादनीयमेव।
तर्हि अत्र स्लैड्स् कृत्वा अहं किं करोमि, अपलोड् कृत्वा स्थापयिष्यामि। तत् छात्रः यदा इच्छति सः तदा द्रष्टुमपि शक्नोति, रेकार्ड् आडियो अपि भवति पाठस्य, तदपि सः श्रोतुं शक्नोति। इदानीं कः समयः इत्युक्ते क्वचित् छात्रः आन्लैन् मध्ये आगन्तुं न शक्नोति चेदपि सः यद् सामग्री भवति, या सामग्री भवति, तां सामग्रीं सः द्रष्टुं शक्नोति। एवमपि वयं कर्तुं शक्नुमः। एतदेव आन्लैन् रूपेण पाठनावसरे प्रयोक्तुमपि शक्नुमः। पुनश्च एतत् सर्वमपि भवन्तः मोबैल् माध्यमेनापि कर्तुं शक्नुवन्ति। सर्वत्र वाटर्मार्क् स्थापितमस्ति। वाटर्मार्क् किमर्थं स्थापितम् इत्युक्ते अग्रे एतस्य लिङ्क् अपि अहं दास्यामि। यदि इच्छन्ति भवन्तः अस्माकं परिसरस्य वेब्सैट् मध्ये मम लिङ्क् भवति, तत्र भवन्तः गच्छन्ति चेत् गूगल् ड्रैव् लिङ्क् अहं दास्यामि, अत्रैव दास्यामि। भवन्तः सर्वमपि पीपीटी इत्यादिकं प्राप्तुं शक्नुवन्ति। शास्त्राणामपि रेकार्डेड् यद् आडियो अस्ति, वीडियो मटीरियल् अस्ति, वीडियो मटीरियल् सर्वं यूट्यूब् मध्ये अप्लोड् न कृतवान् समयाभावात्, तदपि भवन्तः प्राप्तुं शक्नुवन्ति। इतः परम् अहं चिन्तयामि अस्माकं परिसरीयाणां छात्राणां विकासाय तत्र शिक्षाशास्त्रीया प्रवेशपरीक्षा भवति, तस्य आन्लैन् मटीरियल् करणीयमिति अस्ति चिन्तनं। यतः अस्माकं शिष्याः बहवः तत्र किञ्चित् असफलाः संवृत्ताः, अतः शिष्योद्धाराय एव तत् कार्यं करणीयमिति अस्ति। शास्त्राणां तु अध्यापने तु अस्माकं या पारम्परिकी प्रणाली वर्तते तद्वयं जानीमः। वेदस्य वेदोक्तकर्मणाञ्च महत्त्वप्रतिपादनं भवति मीमांसा दर्शनस्य। एतत् सर्वमपि मया एकैकस्य दर्शनस्य यत् मूलम् अस्ति, ये शैक्षिकविचाराः सन्ति, एजुकेशनल् थाट्स्, एजुकेशनल् मेथड्स्, तदेव संगृह्य मया अत्र न्यायदर्शने शिक्षायाः उद्देश्यं भवति। यथा मनोविज्ञाने प्रयोगः एव प्रधानः भवति, एवमेव अत्र मेथड्स् मध्ये विधिषु एक्स्पेरिमेण्टल् मेथड् एव उत्कृष्टः विधिः, प्रयोगविधिरेव उत्कृष्टविधिः इति यथा उच्यते, तद्वदेव न्यायशास्त्रे अनुमानविधिरेव उत्कृष्टः इति। अतः तत्पूर्वकं त्रिविधमनुमानं पूर्वोच्छेषवत् सामान्यतो दृष्टञ्च इति उच्यते किल, अनुमितिकरणम् अनुमानमिति। अनुमानस्य महन् महत्त्वं भवति। प्रत्यक्षपरिकलितमप्यर्थम् अनुमानेन बुभुत्सन्ते तर्करसिकाः इति वचनमपि तत्र वर्तते। अतः अनुमानस्य महत्त्वं भवति न्यायशास्त्रे। किमर्थं नैयायिकाः अनुमानविधेः उपरि तावत् बलं यच्छन्ति अस्माभिः द्रष्टव्यं। शिक्षाशास्त्रिभिः अस्माभिः सर्वेषामपि शास्त्रज्ञानां शास्त्राणां विधयः द्रष्टव्याः भवन्ति। वयं तु कस्यचित् एकस्य शास्त्रस्य कस्यचित् एकस्य विधेः अन्धभक्ताः न भवेम। अस्माभिः हंसो यथा क्षीरमिवाम्बुमध्यात् इति उच्यते किल, नीरक्षीरनयेन अस्माभिः विचाराः शास्त्रैः स्वीकर्तव्याः भवन्ति। अतः न्यायशास्त्रात् के विधयः सन्ति, न्यायशास्त्रीयाः विधयः, मीमांसाशास्त्रीयाः विधयः, मीमांसाशास्त्रस्य उद्देश्यानि कानि, अस्माकम् उद्देश्यानि कानि, अस्माकं शैक्षिक उद्देश्येषु तेषां शैक्षिक उद्देश्येषु कियता प्रमाणेन साम्यानि सन्ति, वैषम्यानि सन्ति, एतत् सर्वमपि अस्माभिः द्रष्टव्यं भवति। वैशेषिकदर्शनानुसारं शिक्षायाः उद्देश्यानि इति अत्यन्तं विशिष्टं दर्शनं भवति वैशेषिकदर्शनम् इति। विशेषः पदार्थेषु सर्वेषु भवति, तर्हि विशेषः विशेषरूपेण प्रतिपाद्यते अस्मिन् दर्शने। तत्र सप्तपदार्थेषु विशेषस्य विशिष्टं महत्त्वं स्थानं कल्पितम् इत्यतः तत्र वैशेषिकदर्शनम् इति अस्ति। वैशेषिकानां विधयः प्रायः सूत्रभाष्यवार्तिकटीकाविधयः प्रायः सर्वेषु दर्शनेषु वर्तन्ते। एवमेव प्लेटो वर्यस्य अनुसारम् एतत्तु एजुकेशन् विषये मया यदा दर्शनम् इति यदा उक्तं तदानीं योगदर्शने शिक्षणविधयः यमनियमासनप्राणायाम प्रत्याहारधारणाध्यान समाधयः इति भवन्ति। परन्तु एतद् द्रष्टव्यम्, एते सर्वे सेल्फ् मेथड्स् भवन्ति, आत्म स्वाध्यायविधयः इति उच्यन्ते। एतेषामपि प्रयोगः कर्तुं शक्यते। अत्र गूगल् ड्रैव् लिङ्क् दत्तमस्ति। एतद् भवन्तः पीपीटी तु दत्तमेव अस्ति मया, एतस्य अनुप्रयोगं भवन्तः कुर्वन्तु, एतद् लिङ्क् स्वीकुर्वन्तु। तत्र मम आडियो भवति, वीडियो भवति, पीपीटीस् भवन्ति, एतेषां प्रयोगं कुर्वन्तु भवन्तः। तत्र भवन्तः सर्वेपि तत्र अस्माकं छात्राः एव, विभिन्नपरिसरीयाः सन्ति चेदपि विभिन्न
राज्यस्य विभिन्नप्रदेशीयाः विभिन्नविश्वविद्यालयीयाः अपि कदाचित् स्युः, भवन्तः प्राप्तुं शक्नुवन्ति। अतः यतः अस्माकं भारतस्य इदम् अथवा शास्त्रपरम्परायाम् अयमेकः अवगुणः यत् वयं मुक्तमनसा किमपि न दद्मः, उदारबुद्धयः न स्मः। वयम् अत्यन्तं सङ्कीर्णचिन्तनं क्वचित् कुर्मः, बहुत्र तथा स्थितिः अस्ति। उदारबुद्ध्या वयं न स्थापयामः। बहवः कार्यं कुर्वन्ति, फेस्बुक् मध्ये न स्थापयन्ति। आचार्यैः वर्णमालानुसारं विविधानां पदार्थानां नामानि कथं भवन्ति इति डिस्प्ले एव कुर्वन्ति। केचन किं भवन्ति, कापिरैट् गच्छति इति कृत्वा तस्य प्रदर्शनमेव न कुर्वन्ति। कार्यं न कुर्वन्ति इति नोच्यते, परन्तु धनलाभार्थं प्रसिद्धि स्वार्थसम्पादनाय केचन एवमपि कार्यं कुर्वन्ति। अस्माकं तु तत्तादृशी बुद्धिः नास्ति। आचार्यैः प्रदर्शिते मार्गे वयं गच्छन्तः स्मः। अतः भवन्तः या कापि सामग्री वा भवतु, तां सामग्रीं तत्र आसादयितुं शक्नुवन्ति। इतोपि एकः विशेषः मया वक्तव्यः यत् आचार्यैः एकं विशिष्टं कार्यं कृतं, यत्र प्री विद्यावारिधि एंट्रेंस टेस्ट इति पूर्व विद्यावारिधि प्रवेश परीक्षा या भवति, तत्र देशस्य विभिन्नेभ्यः भागेभ्यः आगताः प्रायः 70 संख्याकाः छात्राः भागं गृहीतवन्तः। आचार्यैः निःशुल्कं प्रशिक्षणं दत्तं मदन मोहन झा वर्यैः निर्देशकैः रणबीरपरिसरस्य। अनन्तरम् अस्माकं मदन कुमार झा वर्याः मित्रमणयः ते संयोजकाः आसन्। तत्र प्रायः 40 संख्याकाः अहं चिन्तयामि उत्तीर्णाः अभवन्। अहं तु अत्र अस्मि, केचन तिरुपतौ सन्ति, परन्तु आन्लैन् माध्यमेन वयम् अत्यन्तं व्यवस्थितरूपेण पाठितवन्तः। यथा पाठितं तथा प्रश्नाः आगताः। साहित्ये, व्याकरणे, रिसर्च मेथडोलॉजी विषये अस्माकं मनः अत्यन्तं शुद्धमासीत्। आचार्याणां कर्म अपि तत्र निष्कामकर्म आसीत् इत्यतः बहवः छात्राः भिन्नभिन्नराज्यस्य अत्रत्याः अपि द्वित्रवारं विलिख्यापि ये अनुत्तीर्णाः आसन्, तेपि अस्मिन् चक्रे उत्तीर्णाः। अतः अस्माकं यानि कर्माणि सन्ति, सत्कर्माणि, निष्काम कर्माणि, ते कदाचित् विफलानि इव दृश्येरन्, परन्तु सर्वदा सफलान्येव भवन्ति इति उक्त्वा विस्तरभयात् विरमामि। यदि प्रश्नाः सन्ति, भवन्तः मुक्तमनसा स्वीयान् प्रश्नान् प्रकटीकर्तुं प्रभवन्ति। अमुम् अवसरं कल्पितवद्भ्यः मार्गदर्शकेभ्यः आचार्येभ्यः मदन मोहन झा वर्येभ्यः अस्माकं संयोजकाः ये सन्ति मदन कुमार झा वर्याः एवं मकारः मम अत्यन्तं प्रियः भवति। मदन मोहन झा वर्याः भवन्तु, मदन कुमार झा वर्याः भवन्तु, मदन सिंह वा भवन्तु, अथवा ज्येष्ठाः अस्माकं प्रशासकाः मार्गदर्शकाः मुरली कृष्णवर्याः भवन्तु, एते सर्वेपि मकारेण तत्र संलग्नाः वर्तन्ते। अतः एतेषां सर्वेषाम् आशिषः, अनुग्रहः, अनुकम्पा मधुपरि भवतु इति सम्प्रार्थ्य विस्तरभयात् विरमामि। धन्यवादाः। क्षेमाय पुनरागमनाय च। धन्यवादाः महोदयाः। भवन्तः भिन्नभिन्नशास्त्राणां कथम् आभासीय संसाधनानां प्रयोगः करणीयः, का च तेषाम् आवश्यकता इत्यस्मिन् विषये विस्तृततया प्रतिपादितम्। अतः पुनः एकवारं धन्यवादं विज्ञापयामि। इदानीं सत्रस्य समाप्तिर्भविष्यति। त्रिदिवसीय संगणकीय संस्कृत शिक्षण राष्ट्रीय कार्यशालायां द्वितीयस्मिन् दिवसे अत्र ये केऽपि उपस्थिताः वर्तन्ते तत्र विषय विशेषज्ञाः, परिसरस्य निदेशकवर्याः, प्रतिभागिनः, छात्राः, अध्यापकाः, तेभ्यः सर्वेभ्यः धन्यवादान् वितीर्य शान्तिमन्त्रेण एका सूचना अस्ति। शिक्षाशास्त्र विभागस्य सहायकाचार्य डॉक्टर मदन कुमार झा। वस्तुतः अस्माकं परिसर प्राचार्याणाम्, आचार्याणां, निदेशकवर्याणाम् आशीर्वादेन इयं कार्यशाला सम्यक्तया चलति। तस्य प्रमाणं भवति
ये अस्माकं विषय विशेषज्ञाः सन्ति तेषां प्रस्तुतिः। अतः तेषु अन्यतमाः भवन्ति अस्माकं पंडितवर्याः, यतोहि यस्तु क्रियावान् स पंडितः इति उच्यते। अतः तेषां श्रमः, तेषां सहयोगः सर्वदा अस्माभिः प्राप्यते। अतः सर्वेभ्यः साधुवादाः। द्वितीय दिवसे अपि सर्वे संपृक्ताः आसन्। विशिष्य अस्माकं अन्तेवासिनः ये सन्ति, शिक्षाशास्त्री छात्राः, अनन्तरम् अन्ये च प्रतिभागिनः, नाम भारतस्य भिन्न भिन्न राष्ट्रस्य प्रतिभागिनः अत्र समवेताः सन्ति। तेभ्यः अपि साधुवादाः। श्वः अस्याः कार्यशालायाः समापो नाम प्रातः काले 11:15 पुनः भविष्यति। अतः पादोन 11:15 भवन्तः सर्वे यथा दिनद्वयं सम्पृक्ताः आसन् तथा श्वः अपि भवन्तः सम्पृक्ताः भवन्तु। अनन्तरं 2:00 अस्याः कार्यशालायाः समारोह कार्यक्रमः भविष्यति। अतः तत्रापि भवन्तः सम्पृक्ताः भवन्तु इत्येव निवेदयामि। जयतु संस्कृतं, जयतु भारतम्। शान्तिपाठेन अस्य सत्रस्य समापनं भवति। मिलित्वा एव शान्तिपाठं कुर्मः। सर्वे भवन्तु सुखिनः, शांति। जयतु संस्कृतम, जयतु भारतम। सर्वेभ्यः प्रणमामि। सर्वेभ्यः नमो नमः। नमो नमः मित्राणि। हरे कृष्ण। सर्वेभ्यो नमो नमः। नमो नमो। जय शंकर। नमो नमः। जय जगन्नाथ। जय जगन्नाथ। नमो नमः महोदय। जय जगन्नाथ। नमो नमः महोदय। जय जगन्नाथ। सर्वे कथं सन्ति?